श्रीमहादेवस्तोतिरं बृहस्पतिरुवाच जय देव परानन्द जय सित्सत्यविग्रह जय संसारलोगन जय पापहरप्रभो जय परिपूर्णमहादेव जयदेवारिमर्दन जय कल्याणदेवेश जय, जय त्रिपुरमर्दन जयाहङ्कारसद्रुघ्न जय मायाविशापका जय वेदान्तसंवेद्य जय वाचामगोचरा जय राग श्रेष्ठ जय विद्वेशहराग्रज जय साम्ब सदाचार जय देवसमाहित जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृत जय विद्यामहेशान जय विद्याप्रदानिसं जय सर्वाङ्गसम्पूर्ण नागाभरणभूषण जय ब्रह्मविदाम्राप्य जय भोगापवर्गद जय कामहरप्राज्ञ जयकारुण्यविग्रह जय विग्रह, जय भस्मावगुण्डितः जय भस्मरतानां भस्मा तु पाशभङ्कपरायण जय हृत्पङ्कचे नित्यं यदि बि पूजविग्रहः श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थक्लेशनिर्मुक्तो भक्त्या परवशो भवेद्य इदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारङ्गतो भूत्वा परब्रह्माधिगच्छति गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पतिसमो बुद्ध्या गुरुभक्त्या मया समः पुत्रार्तिर्लभते पुत्रान् कन्यार्तिकन्यकामिमान् ब्रह्मवर्चसकामस्तु तदा नो दिनसंशयः तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः इति श्रीमहादेवस्तोत्रं सम्पूर्णम्